त्रयोदशोऽध्यायः ध्यानं बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतिर्धारयन्तीं शिवां भजे। ॐ ऋषिरुवाच एतत्ते कथितं भूप देवी महात्म्यमुत्तमम् एवं प्रभावासा देवी येदं धारयते जगत् विद्या तथैव क्रियते भगवद्विष अणुमायया तया तवमेषवेशयश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपेहि महाराज शरणं परमेश्वरीम् आराधिता सेवनृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरतः स नराधिपः प्रणिपत्य महाभागं तं ऋषिं सितव्रतं निर्विण्णोऽति ममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वेश्यो महामुने सन्दर्शनार्थमम्बाया नदीपूली न समस्थितं स च वेश्यस तपस्तेपे देवी सूक्तं परं जपन् तो तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महिमयीम् अर्हणां च क्रतुस्तस्याः पुष्पधूपाङ्गनितर्पणैः निराहारो यताहारो तन्मनस्को समाहितो ददतुस्तो बलिं चैव निजगात्रा सुभुक्षितम् एवं समाराधयतो स त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्रीं प्रत्यक्षं प्राह चण्डिका। देव्योवाच यत् प्रार्थयतेत्वया भूपत वया च कुलनन्दन मतस तत्प्रापयतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेय उवाच ततो ब्रवे नृपो राज्यमभिभ्रंशयन् यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वेश्यस्ततो ज्ञानं वव्रे निर्विण्णमानसः ममेत्यहमिति प्राङ्गः सङ्गवेच्युतिकारकम्। देव्योवाच स्वल्पेरहो वीरेन्द्रपतेस्त्वं राज्यं प्राप्स्यते भवान् हत्वा रिपु न स्खलितं तव तत्र भविष्यति। मृतश्च भूयः सम्प्राप्य जन्मदेवात् विवस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति। वेश्यवर्यत्वया यश्च वरोऽस्मतोऽभिवाञ्छितः तं प्रयच्छामि संसिद्धये तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरम् बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिषटुताम् एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियर्षभः सूर्याजन्म समासाद्य सावर्णिर्भविता मनुः। एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियर्षभः सूर्याजन्म समासाद्य सावर्णिर्भविता मनुः। क्लीं ॐ जगदम्बार्पणमस्तु।